हरिः ओम्। सर्वेभ्यो नमः। पंचमहायज्ञेषु परिगणितोऽस्ति अश्वमेधयज्ञः, राजसूययज्ञः, देवयज्ञः, ज्ञानयज्ञः। देवयज्ञः अध्यापनं ब्रह्मयज्ञः, पितृयज्ञस्तु तर्पणम्, होमो देवो बलिर्भूतो, नृयज्ञो तिथिपूजनम्। होमो देवो पवर्गस्योच्चारणस्थानं भवति। ओष्ठौ, तालु, दन्ताः, कण्ठः। ओष्ठौ उपूपध्मानीयानाम् ओष्ठौ अतिथियज्ञः कथ्यते। भूतयज्ञः, नृयज्ञः, पितृयज्ञः, देवयज्ञः। नृयज्ञः अतिथियज्ञः कथ्यते। नृयज्ञोतिथिपूजनम् इति श्लोके। कादम्बरी कथायां पुण्डरीकस्यानुरागः कां प्रति आसीत्? कादम्बरीं प्रति, महाश्वेतां प्रति, वासवदत्तां प्रति, तापसीं प्रति। महाश्वेतां प्रति। कादम्बरीं प्रति तु चन्द्रापीडस्य अनुरागः आसीत्। श्रुतेरिवार्थं स्मृतिरन्वगच्छत् इत्यत्र को अलङ्कारः? दृष्टान्तः, अर्थान्तरन्यासः, उपमा, व्यतिरेकः। उपमा इव इति अव्यस्य यदि सुबन्तेन सह अन्वयः भवति चेत् तदानीम् उपमा अलङ्कारः। तक्यः, शस्यः, चत्यः इत्येतेषु पदेषु कः प्रत्ययः? ण्यत्, क्यप्, यत्, ल्यप्। यत् प्रत्ययः। एकं वार्तिकमस्ति। तकि, शसि, चति, यति जनिभ्यो यद्वाच्यः। जातककथाः मूलतः कस्यां भाषायां विरचिताः? प्राकृतभाषायां, पालिभाषायां, संस्कृतभाषायां, आङ्ग्लभाषायां? पालिभाषायां। बौद्धसाहित्यं त्रिपिटके अस्ति। त्रिपिटके त्रयाणां संग्रहः वर्तते। विनयपिटकः, सुत्तपिटकः, अभिधम्मपिटकः। तत्र सुत्तपिटके पञ्चनिकायाः सन्ति। तत्रैव पञ्चसु निकायेषु अन्यतमः निकायः वर्तते खुद्दकनिकायः। खुद्दकनिकाये जातककथाः विद्यन्ते। जातककथानां विषयः भगवतः बुद्धस्य पूर्वजन्मनां प्रसङ्गः। आसु अथर्ववेदस्य शाखा वर्तते। पैपल्लाद, कण्व, तैत्तिरीय, राणायनीय
पैपल्लाद। अथर्ववेदस्य पैपल्लाद शाखायाः पाण्डुलिपिः 5,990 वर्षे जीर्णावस्थायां प्राप्ता वर्तते। तस्याः पाण्डुलिपेः लिपिः आसीत् शारदा। अन्वेषणकर्ता विद्वान् बैरेटा। आर्यः इत्यत्र प्रकृतिप्रत्ययौ ऋण्यत् अर्यघञ् अरयत् आर्ण्यत्। ऋ धातोः ण्यत् प्रत्यये आर्यः इति निष्पद्यते। ऋहलोर्ण्यत् इति सूत्रेण ण्यत् प्रत्ययः पुनः ऋ धातोः यत् प्रत्ययः अपि भवति, परन्तु अर्थः भिन्नः। एकं सूत्रमस्ति अर्यः स्वामि वैश्ययोः। अर्यः एषु असङ्गतं विकल्पं चिनुता। होता च पोता च उद्घाता च होत्रिपोतोद्गातारः। मयूरी च कुक्कुटश्च कुक्कुटमयूर्यौ। अहिश्च नकुलश्च अहिनकुलं। पाणी च पादौ च पाणिपादम्। मयूरी च कुक्कुटश्च कुक्कुटमयूर्यौ। अयं विकल्पः असङ्गतः। कारणं कुक्कुटश्च मयूरी च इति कुक्कुटमयूर्यौ इति विग्रहः साधुः। कुक्कुटपदस्य पूर्वप्रयोगे अयमेव विग्रहः स्यात्। मातृशब्दस्य प्रथमा विभक्तौ बहुवचने किं रूपं स्यात्? मातरः, माताः, मातारौ एतेषु कोऽपि नास्ति। मातरः। मातृशब्दस्य प्रथमायां विभक्तौ रूपाणि सन्ति माता, मातरौ, मातरः। तानि धर्माणि प्रथमान्यासन् इति कस्य सूक्तस्यांशः? पुरुषसूक्तस्य, अग्निसूक्तस्य, इन्द्रसूक्तस्य, विष्णुसूक्तस्य? पुरुषसूक्तस्य। एतदस्ति सम्पूर्णं पुरुषसूक्तम्। अत्र 18 मन्त्राः विद्यन्ते। अन्तिमः मन्त्रः यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् इति वर्तते। वैदिकसंहितासु सर्वाधिकपराक्रमी देवः वर्णितः। इन्द्रः, अग्निः, विष्णुः, पुरुषः। इन्द्रः सर्वाधिकपराक्रमी देवः वर्णितः। सायणभाष्ये नृम्णस्य अर्थात् सेनालक्षणस्य बलस्य महना महत्वेन युक्तः स इन्द्रः। धर्मो रक्षति रक्षितः। इयं पंक्तिः अस्ति हितोपदेशस्य महाभारतस्य रघुवंशस्य मनुस्मृतेः इयं पंक्तिः अस्ति। धर्मो रक्षति रक्षितः।
धर्म एव हतो हन्ति धर्मो रक्षति रक्षितः तस्माद् धर्मो न हन्तव्यो मानो धर्मो हतो वधीत् इति। शैलोन्नतः उदाहरणमस्ति बहुव्रीहि समासस्य, तत्पुरुष समासस्य, कर्मधारय समासस्य, अव्ययीभाव समासस्य, कर्मधारय समासस्य। विग्रहः शैल इव उन्नतः। उपमानपूर्वपद कर्मधारय समासः अत्र विद्यते। शैलोन्नतः। कस्मिन् पदे दीर्घसन्धिः अस्ति? गायकः प्रथमान्यासन् तानीन्द्रियाणि सैव। कस्मिन् पदे दीर्घसन्धिः अस्ति? तानीन्द्रियाणि, तानि इन्द्रियाणि। गायकः अत्र अयादिसन्धिः। प्रथमानि आसन् अत्र यणसन्धिः। सैव सा एव इत्यत्र वृद्धिसन्धिः। तानीन्द्रियाणि अत्र दीर्घसन्धिः अस्ति। पावकः पदस्य सन्धिविच्छेदः भविष्यति। पो अकः, पो एकः, पौ अकः, पौ आकः, पौ आक, पौ अकः। एचोयवायावः इत्यनेन औकारस्य स्थाने आव् आदेशः पावकः। संयोगसंज्ञा भवति द्वयोः वाक्ययोः मध्ये, द्वयोः पदयोः मध्ये, द्वयोः स्वरयोः मध्ये, द्वयोः व्यञ्जनयोः मध्ये। द्वयोः व्यञ्जनयोः मध्ये। सूत्रं विद्यते हलोऽनन्तराः संयोगः। अनन्तराः अव्यवहिताः हलः संयोगसंज्ञाः स्युः। अभवन् वस्तुसम्बन्धः उपमा परिकल्पकः इति कस्य अलङ्कारस्य लक्षणमस्ति? तुल्ययोगितायाः, दीपकस्य, दृष्टान्तस्य, निदर्शनायाः कस्य अलङ्कारस्य लक्षणम्? निदर्शनायाः लक्षणमस्ति। निदर्शनायाः अभवन् वस्तुसम्बन्धः उपमा परिकल्पकः निदर्शना भवेत् सेयं मम्मटेन यथोदिता इति। मेघदूते कस्याः नगर्याः वर्णनमस्ति? द्वारिकायाः, पुष्पपुर्याः, उज्जयिन्याः, विदिशायाः। उज्जयिन्याः। क्रीतुमुन् योगेन पदं स्यात्। कर्तुं, क्रेतुं, करितुं, क्रीतुं, क्रेतुम् इति। डुक्रि करणे धातोः कर्तुं पदं भवति, परन्तु क्री क्रयणे धातोः क्रेतुम् इति पदं स्यात्। क्लेशः फलेन हि पुनर्नवतां विधत्ते। इयं पंक्तिः कुत्रास्ति? कुमारसम्भवे, रघुवंशे, महाभारते, रामायणे। क्लेशः फलेन हि पुनर्नवतां विधत्ते। कुमारसम्भवे।
कुमारसम्भवस्य पञ्चमे सर्गे अस्ति। अद्य प्रभृत्या वनताङ्गितवास्मि दासः क्रीतस्तपोभिरितिवादिनि चन्द्रमौलौ अहनायसा नियमजं क्लममुत्ससर्ज क्लेशः फलेन हि पुनर्नवतां विधत्ते। वार्तिकानि केन विरचितानि? पतञ्जलिना, पाणिनिना, वररुचिना, वरदराजेन। पतञ्जलिना महाभाष्यं विरचितं, पाणिनिना अष्टाध्यायी विरचिता, वरदराजेन लघुकौमुदी विरचिता, वररुचिना वार्तिकानि रचितानि। वार्तिककारः कात्यायनः एव, वररुचिः अपि वर्तते। गद्यात्मको रिक्तस्थानं पूरयत। गद्यात्मको ऋक्, गद्यात्मको साम, गद्यात्मको अथर्वः, गद्यात्मको यजुः। गद्यात्मको यजुः। हरिः वैकुण्ठम् आवसति। वाक्यमेतत् कस्य सूत्रस्य उदाहरणमस्ति? अभिनिविशश्च उपान्वद्ध्याङ्वसः अनुर्लक्षणे तथा युक्तं चानीप्सितम्। उपान्वद्ध्याङ्वसः आ उपसर्गपूर्वक वस धातोः प्रयोगे द्वितीया विभक्तिः आधारे अपि भवति। जगत् इत्यस्य शब्दस्य सप्तम्येकवचने किं रूपम्? जगता, जगते, जगति, जगतोः। जगति इति सप्तम्येकवचने रूपम्। उपगङ्गम् इत्यत्र प्रयुक्तः उपसर्गः कस्य अर्थस्य बोधकः अस्ति? समीपार्थस्य, पश्चादर्थस्य, अत्ययार्थस्य, विभक्त्यर्थस्य। समीपार्थस्य। गंगायाः समीपम् इति उपगङ्गम् अव्ययीभावसमासः। सर्वेषु शयानेषु कमला रोदिति। अस्मिन् वाक्ये सप्तमी विधायकं सूत्रमस्ति। यतश्च निर्धारणं सप्तमी पंचम्यौकारकमध्ये षष्ठी चानादरे यस्य च भावेन भावलक्षणम्। सर्वेषु शयानेषु कमला रोदिति। यस्य च भावेन भावलक्षणम् सप्तमी विधायकं सूत्रमस्ति। जनिकर्तुः प्रकृतिः इत्यस्य सूत्रस्य उदाहरणवाक्यमस्ति। हिमवतः गंगा प्रभवति। मौनात् सत्यं विशिष्यते। तिलेभ्यः प्रतियच्छति माशान्। एषु कोऽपि नास्ति। एषु कोऽपि नास्ति। गायन्ती इत्यस्य पदपरिचयः कः? गै क्षत्रि स्त्रीलिंगम् एकवचनम्। गै लट् प्रथम पुरुष बहुवचनम्। गा शानच् स्त्रीलिंगम् एकवचनम्। एषु कोऽपि सम्यक् नास्ति। गै क्षत्रि स्त्री एकवचनम्। गायन् इति पुल्लिंगे
शत्रन्तरूपमस्ति गायन्ति पचन्ति इत्यादीनि रूपाणि स्त्रीलिङ्गे एकवचने शत्रान्तानि भवन्ति। जाड्यं धियो हरति सिञ्चति वाचि सत्यं मानोन्नतिं दिशति पापमपाकरोति इत्यत्र छन्दः वर्तते। अनुष्टुप् छन्दः वसन्ततिलका इन्द्रवज्रा वंशस्थ वसन्ततिलका वसन्ततिलकायाः लक्षणमस्ति उक्ता वसन्ततिलका तभजा जगौगः। एषु कस्मिन् पदे अनीयर प्रत्ययः नास्ति। चयनीयं बुबोधिषणीयं छिदेलिं शंसनीयम्। छिदेलिम् इत्यत्र अनीयर प्रत्ययः नास्ति। शुद्धः विकल्पः छिदेलिम स्थाने छिदेलिमः देयः आसीत्। तत्र केलिमर् उपसंख्यानमिति केलिमर् प्रत्ययः भवितव्यः आसीत्। असंगतं पदमस्ति। वस्तव्य वास्तव्यः, गै यत् गेयः, लू यत् लाव्यः, जन यत् जन्यः। लू यत् लाव्यः यतोहि अयं प्रयोगः कर्तरि न भवति। कर्मणि भावे च भवति। कारणं वसेस्तव्यत् कर्तरिणिच्च इति वार्तिकं वर्तते। पुनः सूत्रमस्ति भव्य गेय प्रवचनीयोपस्थानीय जन्याप्लाव्यापात्या वा इति विकल्पेन कर्तरि अपि प्रयोगः। परन्तु लू यत् इति कर्तरि प्रयोगः न भवति। अन्येषां त्रयाणामपि विकल्पानां प्रयोगः कर्तरि अपि भवति। शम्भुः राजते इत्यत्र सन्धिपदमस्ति। शम्भु राजते, शम्भो राजते, शम्भुस् राजते एतेषु कोऽपि नास्ति। शम्भू राजते दीर्घः ऊकारः भवति। कारणं रोरि इति सूत्रं ढ्रलोपे पूर्वस्य दीर्घोणः इति सूत्रं च। मनसि वचसि काये पुण्यपीयूषपूर्णाः त्रिभुवनमुपकारश्रेणिभिः प्रीणयन्तः परगुणपरमाणून् पर्वतीकृत्य नित्यं निजहृदि विकसन्तः सन्ति सन्तः कियन्तः। अस्मिन् श्लोके विकसन्तः इति पदे कः प्रत्ययः? शत्रुप्रत्ययः, शानच् प्रत्ययः, क्त प्रत्ययः, अच् प्रत्ययः? शत्रुप्रत्ययः। अनेन श्लोकेन सम्बद्धेषु चतुर्षु विकल्पेषु एकः विकल्पः असङ्गतः विकल्पः अस्ति।
सः कः? उपकारश्रेणिभिः षष्ठी तत्पुरुषः त्रिभुवनं द्विगुः निजहृदि द्वन्द्वः पुण्यम् एव पीयूषम् इति पुण्यपीयूषम्। निजहृदि अत्र द्वन्द्वसमासः न संभवः, अतः एव पदसमासयोर्मध्ये अयं विकल्पः असङ्गतः अस्ति। मनसि वचसि हृदि इत्येतेषु पदेषु का विभक्तिः अस्ति? सप्तमी, प्रथमा, पंचमी, तृतीया। सप्तमी विभक्तिः त्रिषु अपि पदेषु वर्तते। श्लोकेऽस्मिन् किं छन्दः? मन्दाक्रान्ता, हरिणी, शिखरिणी, मालिनी। मालिनी छन्दः। मालिनी छन्दसः लक्षणमस्ति ननमययुतेयम् मालिनी भोगिलोकैः। प्रतिचरणम् अक्षरसङ्ख्या 15 भवति। महाभारते यक्षप्रश्नानाम् उत्तराणि कः दत्तवान्? विदुरः, कृष्णः, अर्जुनः, युधिष्ठिरः। युधिष्ठिरः। अभिज्ञानशाकुन्तलस्य चतुर्थाङ्कस्य कति श्लोकाः प्रसिद्धाः? 4, 5, 3, 7। 4 श्लोकाः प्रसिद्धाः। काव्येषु नाटकं रम्यं तत्र रम्या शकुन्तला तत्रापि चतुर्थोऽङ्कस्तत्र श्लोकश्चतुष्टयम्। तत्र श्लोकचतुष्टयम्। ग्लानः, म्लानः इत्येतयोः पदयोः कः प्रत्ययः? क्त प्रत्ययः, शत्रु प्रत्ययः, शानच् प्रत्ययः। एतेषु न कोऽपि। क्त प्रत्ययः ग्लै म्लै धातु अशुद्धं वाक्यम् अस्ति। सः त्वां मांस अन्तरा उपविष्टः। अधुना एषः जगत् शून्यमिव प्रतिभाति। न जनस्याग्रतो गच्छेत्। अहो मधुरमासां कन्यकानां दर्शनम्। अशुद्धं वाक्यमस्ति एतेषु वाक्येषु। अधुना एषः जगत् शून्यमिव प्रतिभाति। जगत् इति विशेष्यपदं नपुंसकलिङ्गे अस्ति, अतः एषः अस्मिन् पदे अपि नपुंसकलिङ्गं भवेत्। एतत् जगत् इति। दा धातोः सन्दर्भे असङ्गतं विकल्पं चिनुत। ददन्तु लोट्लकारे प्रथमपुरुषस्य बहुवचनं, दद्यां विधिलिङ्गलकारे उत्तमपुरुषस्य एकवचनं, अददुः लङ्लकारे प्रथमपुरुषस्य बहुवचनं, दत्तः लट्लकारे प्रथमपुरुषस्य द्विवचनं। ददन्तु लोट्लकारे प्रथमपुरुषस्य बहुवचनम् इति असङ्गतम् अशुद्धमस्ति। यतोहि दाधातोः लोट्लकारे रूपाणि चलन्ति। ददातु, दत्तां, ददतु
ददतु इति रूपं साधु न तु ददन्तु। मरुन्मन्दं मन्दं दलितमरविन्दं तरलयन्। पंक्तौ छन्दः वर्तते। मंदाक्रांता, पुष्पिताग्रा, शिखरिणी, हरिणी। शिखरिणी छन्दः। लक्षणं विद्यते रसैरुद्रैश्चिन्ना यमनसभलागः शिखरिणी। मुनित्रयनाम्ना प्रसिद्धाः सन्ति। पाणिनि कात्यायनात्रयः, पतंजलि काश्यप वररुचयः, पाणिनि पतंजलि वररुचयः, अत्रि पाणिनि नारदाः। मुनित्रयम् अस्मिन् गणे के मुनयः सम्मिलिताः सन्ति? पाणिनि, पतंजलि, वररुचयः। वररुचिः अर्थात कात्यायनः। यं यं पश्यसि तस्य तस्य पुरतः मा ब्रूहि दीनं वचः इति कविः कं कथयति? चातकं, मानवं, देवं, श्रृगालम्। चातकम् संपूर्णः श्लोकः वर्तते। रे रे चातक सावधान मनसा मित्रक्षणं श्रूयताम्। अम्बोधा बहवो हि सन्ति गगने सर्वेऽपि नैतादृशाः। केचिद्वृष्टिभिरार्द्रयन्ति वसुधाम् गर्जन्ति केचिद्वृथा। यं यं पश्यसि तस्य तस्य पुरतः मा ब्रूहि दीनं वचः। अनश्वः इत्यत्र कः समासः? नञ् तत्पुरुषः, प्रादि तत्पुरुषः, गति तत्पुरुषः, उपपद तत्पुरुषः। नञ् तत्पुरुषः न अश्वः इति अनश्वः। चित्रगुः इत्यत्र कः समासः? द्वन्द्वः, तत्पुरुषः, कर्मधारयः, बहुव्रीहिः। बहुव्रीहिः। चित्राः गावो यस्य सः इति विग्रहः। समास विग्रह दृष्ट्या असंगतं पदमस्ति। शोके पतितः, शोकपतितः, मेघम् अत्यस्तः, मेघात्यस्तः, खड्गेन हतः, खड्गहतः, आचारेण कुशलः, आचारकुशलः। असंगतं पदम्। शोके पतितः इति शोकपतितः न भवति। शोकं पतितः, शोकम् इति द्वितीया स्यात्। सूत्रं विद्यते द्वितीया श्रितातीतपतितगतात्यस्तप्राप्तापन्नैः। सः कटे आस्ते वाक्ये प्रयुक्तः आधारः अस्ति। वैषयिकाधारः, औपश्लेषिकाधारः, अभिव्यापकाधारः, मूलाधारः। औपश्लेषिकाधारः अस्मिन् वाक्ये प्रयुक्तः। राजन् इत्यस्य शब्दस्य तृतीयैकवचने किं रूपं स्यात्? राज्ञा, राज्ञे, राज्ञिना, राज्ञेन। राज्ञा इति रूपं स्यात्।
मार्ग्यः पदे कः प्रत्ययः? णवुल्, ण्यत्, क्यप, घञ्। ण्यत् प्रत्ययः। मृजेर्विभाषा विकल्पेन क्यप् प्रत्ययः अपि भवति, परन्तु तदानीं रूपं मृज्यः इति भवति। अत्र तु मार्ग्यः इति रूपं पृष्टमस्ति। दशभिः वर्षैः अध्ययनं समाप्तम् इति वाक्यं केन सूत्रेण निष्पद्यते? प्रकृत्यादिभ्यः उपसंख्यानं दिवः कर्म च अपवर्गे तृतीया हेतौ। अपवर्गे तृतीया। एषु कस्मिन् पदे क्तवतु प्रत्ययस्य प्रयोगो नास्ति? उक्तवान्, निन्दितवान्, नीयमानः, शयितवान्। नीयमानः अत्र क्तवतु प्रत्ययस्य प्रयोगः नास्ति। अनन्तरोदीरितलक्ष्मभाजौ कस्य छन्दसः लक्षणमस्ति? वंशस्थस्य पुष्पिताग्रायाः उपजातेः शिखरिणेः। उपजातेः। अनन्तरोदीरितलक्ष्मभाजौ पादौ यदीयावुपजातयस्ताः इत्थं किलान्यास्वपि मिश्रितासु वदन्ति जातेष्विदमेव नाम। असंगतं वाक्यं चिनुत। प्रातः आरभ्यं सायं यावत् त्वम् अत्रैव तिष्ठ। वैशम्पायनो मुहूर्तमिव ध्यात्वा सादरम् अब्रवीत्। उत्थाय हृदि लीयन्ते दरिद्राणां मनोरथाः। एतानि सर्वाणि शुद्धानि वाक्यानि सन्ति। किं वाक्यम् अशुद्धमस्ति? प्रातः आरभ्यं सायं यावत् त्वमत्रैव तिष्ठ। आरभ्यम् इति न स्यात् आरभ्य इति भवेत्। अचिरादेव वृष्टिर्भविष्यति इति वाक्ये कति अव्ययपदानि सन्ति? एकं, द्वे, त्रीणि, एकमपि नास्ति। वाक्यस्मिन् कति अव्ययपदानि? द्वे अव्ययपदे स्तः अचिरात् तथा एव। असंगतं कथनं चिनुत। साधुः साध्वी, बुद्धिमान् बुद्धिमति, कटुः कट्वी, कृशः कृशा। बुद्धिमान् बुद्धिमति। तकारोत्तरवर्ती ह्रस्व इकारः न स्यात् बुद्धिमति इति असंगतमस्ति, अशुद्धमस्ति। बुद्धिमती इति भवेत्। विमलः मह्यं सहस्रं धारयति। वाक्यमेतत् कस्य सूत्रस्य उदाहरणं भवितुं शक्नोति? तुमर्थाच्च भाववचनात् स्पृहेरीप्सितः हितयोगे च धारेरुत्तमर्णः। धारेरुत्तमर्णः। अशुद्धं वाक्यं चिनुत। शशिना सह याति कौमुदी उपदेशो हि मूर्खाणां प्रकोपाय न शान्तये। पशुभिः पिबन्ति जलं
भुवनम् अभितः वाटिका। अशुद्धमस्ति पशुभिः पिबन्ति जलम् इति अशुद्धम्। शुद्धं किं स्यात् पश्यामः। पशवः पिबन्ति जलम् एतद् भवेत्, अथवा पशुभिः पीयते जलम् इति कर्मवाच्ये भवेत् साधु। धन्यवादः। प्रणामाः।